या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। पुनः एकवारं समूहस्य अस्य संस्थापकानां परम पूज्यानाम् आभारं प्रकटयामि। एवञ्च अहं पुनः वैयाकरणसिद्धान्तकौमुद्याः प्रथमभागस्य अध्यापनार्थम् अत्र समुपस्थितोऽस्मि। यः गणतन्त्रदिवसः आसीत् तस्य कृते भवतां समेषां स्वागतं, बधाई। तत्र गणतन्त्रदिवसः राष्ट्रीयपर्व वर्तते। पुनः अद्य समुपस्थितोऽस्मि अत्र मङ्गलाचरणोपरि विचारः प्रचलति। अधुना सम्भवतः अद्य एकादश दिनं वर्तते, एकादश पाठः वर्तते। तत्र अति लघुना एव अति संक्षेपेणैव प्रयासः प्रचलति, पाठः विचारः प्रचलति। तत्र ये समुपस्थिताः सन्ति तेषां भवतामपि समेषां विदुषां छात्राणां कास्याः गौरवभूतानां समेषां प्रांशु तिवारी महोदय आचार्याः समेषां स्वागतं व्याहरामि। दुर्गाप्रसाद मिश्र महाभागाः तेषामपि स्वागतं व्याहरामि। अत्र ये समुपस्थिताः पश्यन्ति, अनन्तरं च पश्यन्ति, बहवः भवन्ति अनन्तरमेव पश्यन्ति, तेषामपि समेषां स्वागतं करोमि, स्वागतं व्याहरामि। तत्र किमस्ति, मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति मङ्गलाचरणं वर्तते। अत्रोपरि विचारः प्रचलति। तत्र वैयाकरण मुनित्रयम् इत्यस्य उपरि विचारः सञ्जातः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणपदार्थस्यापि विचारः सञ्जातः। सिद्धान्तपदार्थः कः इत्यपि विचारः सञ्जातः। कौमुदीपदार्थः कः, कस्य कस्य अर्थः सम्भवति कौमुदीपदस्य इति सर्वोऽपि विचारः सञ्जातः। अधुना कौमुदीयं विरच्यते, मङ्गलघटके इयं शब्दः वर्तते, कौमुदीयं विरच्यते इति। तत्र इयं शब्दः आगतः, इदं शब्दात् इयमिति भवति। तत्र इयमिति पदः, इयमिति पदम् इत्याकारकस्य पदस्य प्रयोगः वर्तते। तत्र जानीमः भो, इयं शब्दस्य, इदं शब्दस्य च कुत्र प्रयोगः भवति इति नियमः वर्तते। समेषां शब्दानां प्रायः कोशादिना किमस्ति, अर्थस्य निर्धारणं वर्तते। अतः कोशेन यः अर्थः निर्धार्यते तमर्थैव बोधयति शब्दः। शक्त्या अन्यस्य अर्थस्यापि बोधनं करोति, किन्तु व्यापारः भिन्नः भवति। तत्र शब्द शक्त्या तु भवितुं न अर्हति। अतएव अभिधेयः मुख्यः प्रथमः अर्थाय भवति
स शक्त्य उपस्थितः यः अर्थः भवति सैव भवति। तर्हि तस्य तु बोधः केन भवति? कोशादिना यस्य शब्दस्य यस्मिन् अर्थे शक्तिः निर्धारिता भवति तस्यैव अर्थस्य बोधः भवति शक्त्या। तर्हि तत्र इदं शब्दस्यापि वर्तते वृद्धव्यवहारेण, इदं शब्दस्यापि कस्मिन् अर्थे शक्तिः वर्तते, कस्य अर्थस्य बोधकः भवति इदं शब्दः इति अवश्यमेव ज्ञातव्यः। तर्हि पश्यन्तु, इदमस्तु सन्निकृष्टम् इति वृद्धोक्तं वर्तते, वृद्धोक्तिः वर्तते, इदमस्तु सन्निकृष्टम्, अर्थात इदं शब्दः सन्निकृष्टार्थ विषयक बोधकः भवति। सन्निकृष्टार्थ विषयस्य बोधकः भवति इदं शब्दः। इदमस्तु सन्निकृष्टम् इति वृद्धोक्त्या यथा पश्यन्तु, किमस्ति? अयं घटः प्रत्यक्ष विषयीभूतः अति समीपवर्ती यः घटः भवति तस्य कृते वदति भो अयं घटः वर्तते। तथैव यदि पुस्तकं भवति समीपवर्ती, वस्त्रं भवति तर्हि वदति इदं पुस्तकमस्ति, इदं वस्त्रं वर्तते। एवमेव च यदि स्त्रीत्वविशिष्टार्थः शाटिका इत्यादयः भवन्ति तर्हि वदति इयं शाटिका वर्तते। अतः प्रत्यक्ष विषयीभूतः यः पदार्थः भवति, अति सन्निकृष्टार्थ विषयः यः भवति, तस्यैव अर्थस्य तस्यैव विषयस्य बोधकः इदं शब्दः भवति। इति लोकव्यवहारात् वृद्धव्यवहारात् च ज्ञायते। तर्हि अत्रापि पश्यामः, यथा घटादयः यदा सन्निकृष्टाः भवन्ति, प्रत्यक्ष विषयीभूताः भवन्ति, तदैव इदं शब्दस्य प्रयोगः क्रियते। तथैव प्रकृतस्थलेपि पश्यामः, भो यस्य कृते अत्र इयं शब्दस्य प्रयोगः वर्तते सा अर्थः अत्र सन्निकृष्टः वर्तते न वा? तर्हि वदामि, नास्ति भो, इयं शब्दस्य अर्थः वैयाकरणसिद्धान्तकौमुदीति। यद्यपि अयमिति प्रयोगः करणीयः, यतोहि वैयाकरणसिद्धान्तकौमुदी इत्यस्य अर्थः वर्तते ग्रन्थः। वैयाकरणसिद्धान्तकौमुदी नामकः यः ग्रन्थः वर्तते तस्य बोधकः, तथापि कौमुदीगतस्त्रीत्वस्य आरोपात् तत्र इयमिति शब्दस्य प्रयोगः कृतः वर्तते। अतः तत्र वैयाकरणसिद्धान्तकौमुदी इति किमस्ति? अधुना निष्पन्ना सन्निकृष्टा वर्तते न वा? अधुना इत्युक्ते मङ्गलाचरणविरिचनसमये वैयाकरणसिद्धान्तकौमुदी इति सन्निकृष्टा वर्तते न वा इति तु भवन्तः अपि ज्ञातुं शक्नुवन्ति। भवन्तः सर्वेपि बुद्धिशालिनः सन्ति, प्रतिभाशालिनः सन्ति, अतः ज्ञातुं शक्नुवन्ति भो मङ्गलाचरणविरिचनसमये वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थः वर्तते न वा? तर्हि कश्चिदपि न वदति भो वर्तते, यतोहि तदानीं तु ग्रन्थस्य आरम्भोऽपि न सञ्जातः। यतोहि ग्रन्थ मङ्गलाचरणं किं वर्तते? ग्रन्थस्य आरम्भः तु संज्ञाप्रकरणतः भवति, तत्तु समीपवर्ती पूर्वसमीपवर्ती वर्तते। अतः किमस्ति? वैयाकरणसिद्धान्तकौमुदी मङ्गलाचरणलेखनसमये वैयाकरणसिद्धान्तकौमुदी वाहि जगति किमस्ति? बाह्यजगति सन्निकृष्टा नास्ति। तर्हि कथं तस्य कृते इयं शब्दस्य प्रयोगः कृतः? इयमिति शब्दस्य प्रयोगः कृतः। इदं शब्दस्य प्रयोगः किमर्थं कृतः श्रीमता दीक्षितमहोदयेन? तर्हि तत्र वक्तव्यं, भो महोदयः, जगद्विधा वर्तते।
एकः बाह्यार्थजगत् वर्तते यत्र अस्माभिः व्यवह्रियते, एकश्च बौद्धार्थः वर्तते, बौद्धजगत् वर्तते। तत्र अर्थाः द्विधा भवन्ति, एका बहिस्थाः भवन्ति, अपि च बुद्धिस्थाः अपि भवन्ति। बौद्धः अपि अर्थः भवति। अर्थः द्विधा, एकः बाह्यार्थः, अपरश्च बौद्धः अर्थः भवति। तत्र वैयाकरणैः तावत् बौद्धार्थः स्वीकृतः वर्तते। अतः तत्र बौद्धार्थः भवति। किमर्थं स्वीक्रियते? तर्हि यस्य अर्थस्य किं नास्ति, बहिः प्रतीतिः न भवति, स अर्थः अपि वर्तते। कुत्र वर्तते? बुद्धौ वर्तते, बुद्धिस्थः वर्तते। यतोहि प्रतीतिः भवति, तादृशी प्रतीतिः भवति, अतः प्रतीत्या एव तादृशार्थः वर्तते इति स्वीक्रियते। सर्वैरपि च स्वीक्रियतामिति। यतोहि भवति एष वन्ध्या श्रुतो याति खपुष्पकृतशेखरः कूर्मक्षीरचयस्नातः सशृङ्गधनुर्धरः इत्यादि कश्चित् वदति चेत् अन्यः हसनं करोति। कश्चित् वदति एष वन्ध्या सुतः आगच्छति। वन्ध्या उक्ते यस्य किं न भवति, यस्याः पुत्रं न भवति, पुत्री वा न भवति, सा वन्ध्या उच्यते जगति। किन्तु यदि कश्चित् वदति तस्याः सुतः आगच्छति, पुत्रः आगच्छति, पुत्री वा आगच्छति, यदि कश्चित् वदति चेत् हसनं करोति अन्यः यः शृणोति। यतोहि वन्ध्या यदि अस्ति तर्हि तस्य तत्सम्बन्धी सुतः न भवितुम् अर्हति। किन्तु हसनं तु करोति, अतः ज्ञायते एतादृश अर्थः एव न भवति चेत् हसनं किमर्थं करोति, उपहासं किमर्थं करोति? किन्तु करोति, अतः ज्ञायते यत् किमस्ति, अस्तु बाह्यार्थः नास्ति, किन्तु बुद्धौ तु वर्तते एव, बुद्धिस्थः तु वर्तते एव। बुद्धौ सर्वमपि संसारजातं वर्तते, अतः बुद्धौ वर्तते। तस्मात् यद्यपि बाह्यजगति वन्ध्यापि वर्तते, सुतोपि वर्तते, किन्तु वन्ध्यासुत इत्यनयोः यः सम्बन्धः स न प्रसिद्धः, किन्तु बुद्धौ तदपि प्रसिद्धः। अतः बुद्धिस्थः पदार्थः स्वीक्रियते। अपि च तदा कौमुदी किमस्ति, वैयाकरणसिद्धान्तकौमुदी इति यद्यपि बाह्यजगति नास्ति, किन्तु श्रीमता दीक्षितमहोदयस्य बुद्धौ तु वर्तते एव। वैयाकरणसिद्धान्तकौमुदी कुत्र वर्तते? बुद्धौ तु वर्तते एव, अतएव लेखनं करोति, अतएव लिखितं तैः, अन्यथा तु लेखनमेव न कर्तुं शक्नोति। किन्तु लिखितं कार्यं दृष्ट्वा कारणमनुमीयते, अतः तेषां बुद्धौ वैयाकरणसिद्धान्तकौमुदी सन्निकृष्टा आसीत् तस्मिन् समयेपि। अतः तैः अतएव इयं शब्दस्य प्रयोगः कृतः। अपि च सांख्यनये किं भवति, कार्यमपि सत् भवति, अर्थात् कारणे तिरोभूतं भवति, अव्यक्तं भवति, किन्तु कारणं कार्य भवत्येव। तर्हि यत्रापि सूक्ष्मरूपेण कौमुदी तु वर्तते एव, तस्मात् तत् इयं शब्दस्य प्रयोगः कर्तुं शक्यते, नास्ति तत्र अनुपपत्तिः। एवमेव च तत्र इयं शब्दविषये बहुधा विवादः वर्तते, बहुधा प्रतिपत्तिः वर्तते, शास्त्रेषु अधिकं न वच्मि। तत्र संक्षेपेणैव विचारः प्रचलति। अधुना पुनः इयं शब्दस्य प्रयोगः सञ्जातः। अधुना विरच्यते इति प्रयोगपदं वर्तते, तस्योपरि विचारः क्रियते। भो, विरच्यते इत्यत्र लट् लकारः वर्तते।
वर्तमानार्थ लट् लकारः कस्मिन् काले भवति तर्हि वर्तमाने लटि सूत्रेण वर्तमानकाले लट् लकारः आगच्छति। तर्हि तत्रापि वक्तव्यं वैयाकरण सिद्धांत कौमुद्याः लेखनं तु कुछ संज्ञा प्रकारातः भवति, मंगलाचरणं तु तद् घटकीभूतः नास्ति। तस्मात् तत्र विरच्यते इति वर्तमानकालस्य किमर्थं प्रयोगः कृतः, तत्र कर्तव्यं भविष्यत्कालस्य प्रयोगः कर्तव्यः। यतो हि वैयाकरण सिद्धांत कौमुदी तु रचयिष्यमाणं वर्तते, न तु तस्य रचना मंगलाचरण कालतः एव तस्य रचना प्रचलति, अपितु तस्य रचना तु अथ संज्ञा प्रकरणम् इत्यतः तस्य रचना प्रचलति। तर्हि तत्र रचयिष्यमाणा वर्तते कौमुदीति, न तु तत्र तस्य रचना अधुना संजाता वर्तते, प्रचलति वा। अतः किमर्थं तत्र मंगलाचरण लेखन समये किमर्थं वैयाकरण सिद्धांत कौमुदीयं विरच्यते इति प्रयोगः, विरच्यते इति लट् लकारस्य प्रयोगः किमर्थं कृतः। तर्हि तत्र वक्तव्यं भो वर्तमान सामीप्ये वर्तमानवद्वा इत्यनेन किं भवति, वर्तमान समीपेपि यदि भवति तर्हि किं भवति, लट् लकारस्य वर्तमानार्थकस्य लट् लकारस्य प्रयोगः भवितुम् अर्हति। अतः अत्र समीपे वर्तते एव, अतः एवमेव किमस्ति, वैयाकरण सिद्धांत कौमुदी यद्यपि रचयिष्यमाणा वर्तते तथापि वर्तमान समीपे तु अस्त्येव, तस्य सामीप्यं तु अस्त्येव। अतः किमर्थं लट् लकारस्य प्रयोगः कृतः। अपि च मंगलाचरणं यदि ग्रंथ घटकीभूतः एव स्वीक्रियते, ग्रंथस्य घटकः एव वर्तते, तदा तु किमस्ति, मंगलाचरणतः एव वैयाकरण सिद्धांत कौमुदी नामकस्य ग्रंथस्य आरम्भः प्रचलति, लेखनं प्रचलति इति धिया तत्र विरच्यते इत्यस्य प्रयोगः तैः कृतः, तत्र नास्ति अनुपपत्तिः। अधुना तत्र विपूर्वकरच धातोः अर्थः कः, तर्हि विपूर्वकरच धातोः अर्थः तत्र रच प्रतियत्ने प्रतियत्नो नाम गुणाधानम् इति धिया प्रतियत्नो गुणाधानं वर्तते, प्रतियत्नः वर्तते। रचधात्वर्थः कः चेत् प्रतियत्नः, प्रतियत्नो नाम गुणाधानं, गुणस्य आधानं भवति चेत् एतदर्थः एव प्रतियत्नार्थक, अयमेव प्रतियत्न शब्दस्य अर्थः। तर्हि अत्र वक्तव्यं भो प्रतियत्नो नाम गुणाधानं, गुणस्य आधानं क्रियते इति प्रतियत्नः भवति। तर्हि वदति भो प्रतियत्न गुणस्य आधानं कुत्र भवति, यत्र गुणिनः द्रव्यस्य सिद्धिः भवति, प्रथमतः यदा सिद्धः पदार्थः भवति तत्रैव किं कर्तुं शक्यते, गुणस्य आधानः कर्तुं शक्यते, गुणाधानं भवति, सिद्ध पदार्थे एव गुणाधानं भवति। अत्र वैयाकरण सिद्धांत कौमुदी इति सिद्ध पदार्थः एव नास्ति, अतः कथं तत्र किं क्रियते, प्रतियत्ने प्रतियात्नार्थक गुणाधानार्थक रच धातोः किमर्थं प्रयोगः कृतः, यतो हि तस्य तु सिद्धः एव नास्ति अधुना। तर्हि तत्र वक्तव्यं यतो तत्र तु विनिर्मीयते इत्यर्थक शब्दस्य प्रयोगः करणीयः, तत्र यतो हि तत्र वैयाकरण सिद्धांत कौमुदी विनिर्मीयते इति अर्थस्य एव प्रतीतिः भवति, सा अर्थः तु विरच्यते इत्यनेन न आगच्छति। तर्हि कथम् अत्र विपूर्वकरच धातोः प्रयोगः उपपन्नः वर्तते, तस्य संगतिः कथं भवति इति चेत् विचार्यते भो, इति चेत् विचार्यते भो किमस्ति, विपूर्वक अधुना एव संजातं वर्तते, तत्र यद्यपि वैयाकरण सिद्धांत कौमुदी इति किमस्ति सिद्धमपि वर्तते, बाह्य जगति न सिद्धं चेत्
बौद्धौ बुद्धिस्था तु वर्तते एव, बुद्धिस्था तु सिद्धा एव वर्तते। अतः किमस्ति, वैयाकरण सिद्धांत कौमुदी सिद्धा वर्तते। तस्मात् तत्र विपूर्वक रचधातु तत्र गुणाधानमपि कर्तुं शक्यते। अतः विपूर्वक रचधातु प्रयोगः तत्र संगतः एव न संगतः। अथवा यदि उच्यते तत्र विनिर्मीयते इत्यर्थक एव, इत्यर्थकस्य प्रतीतिः कथं भवति इति चेत् उच्यते तत्र विनिर्मीयते शब्दविन्यासादि रूपः अर्थः अपि विपूर्वक रचधातोः भवितुम् अर्हति। यतोहि झटिति एव शीघ्रमेव तस्य उपपादनं कृतं वर्तते मया, यत् धातूनाम् अनेकार्थत्वादिति। धातूनाम् अनेकार्थत्वं, तस्मात् धातवः अनेकार्थाः भवन्ति, अनेकार्थकाः भवन्ति इति धिया अत्र विपूर्वकरचधातुरपि अनेकार्थकः वर्तते। तस्मात् तस्य अर्थः प्रतियत्नोऽपि भवति, तस्य अर्थः शब्दविन्यासरूपो अर्थोऽपि भवति, विनिर्माण इत्यर्थोऽपि भवति। अतः विनिर्मीयते इत्यर्थकोऽपि विपूर्वकरचधातुः वर्तते। तस्मात् तत्र विपूर्वकरचधातोः प्रयोगस्य संगतिः नास्ति। अतः तत्र विरच्यते इति प्रयोगस्य संगतिः भवति, एवं रीत्या करणीया। पुनः अस्तु, इयं वैयाकरण सिद्धांत कौमुदी विरच्यते इति प्रायः मंगल श्लोकस्य व्याख्या संजाता वर्तते, किन्तु लिखितं वर्तते भो संबंधस्याधिकारी च विशेषच प्रयोजनं विनानुबंधं ग्रंथादौ मंगलं न प्रशस्यते। अतः संबंधाधिकारी विषय प्रयोजन इति अनुबंध चतुष्टयस्य निरूपणं करणीयं ग्रंथादौ एव, अन्यथा श्रोतॄणां प्रवृत्तिरेव न भविष्यति। अतः श्रोतृ प्रवृत्तये किं करणीयं, ग्रंथादौ संबंधाधिकार अनुबंध चतुष्टयस्य निरूपणं करणीयं। संबंधाधिकारी विषय प्रयोजनस्य प्रवृत्ति प्रयोजक ज्ञान जनक ज्ञान विषयत्वम् अनुबंधत्वम् अतस्य च प्रयोगः करणीयः। अतः अनुबंधस्य प्रयोगः अवश्यमेव करणीयः। तर्हि पुनः वदति भो किं नाम अनुबंधत्वं चेत् मया उक्तमेव, संबंधाधिकारी विषय प्रयोजनमिति अनुबंधाः भवन्ति। संबंधाद्यन्यतमत्वम् अनुबंधत्वम् अथवा प्रवृत्ति प्रयोजक ज्ञान जनक ज्ञान विषयत्वम् अनुबंधत्वम् इति अनुबंध सामान्यस्य लक्षणं वर्तते। प्रवृत्ति प्रयोजक ज्ञान जनक ज्ञान विषयत्वम्, प्रवृत्ति प्रयोजकं यद् ज्ञानं तादृश ज्ञान जनकं चेत् ज्ञानं तादृश ज्ञान विषयत्वम् अनुबंधत्वम् इति अनुबंध सामान्यस्य लक्षणं भवति। एतदनु अनुबंध लक्षणं कुत्र गच्छति, संबंधाधिकारी विषय प्रयोजन इति चतुर्ष्वपि गच्छति। कथम् इति चेत् वदामि भो। अतः अनुबंध चतुष्टयस्य निरूपणम् अवश्यमेव करणीयम्, अन्यथा श्रोतॄणां प्रवृत्तिरेव न भविष्यति। यदि संबंधस्य ज्ञानं न भवति, यदि अधिकारिणः ज्ञानं न भवति, यदि विषयस्य ज्ञानं न भवति, यदि प्रयोजनस्य ज्ञानं न भवति चेत् श्रोतॄणां प्रवृत्तिरेव न भवति। अतः छात्राणां प्रवृत्तिरेव न भवति। तस्मात् किं करणीयम्, अवश्यमेव अनुबंध चतुष्टयस्य निरूपणं करणीयम्। एतत्तु सर्वत्रैव शास्त्रेषु आदौ प्रायः ग्रन्थादौ भवत्येव। अतः सर्वैरपि विचारणीयं वर्तते एतत् सर्वम्। अतः अत्र कथं तर्हि ज्ञातव्यं, यदि अनुबंध ज्ञानं न भवति चेत् किं न भवति, कस्मिंश्चिदपि विषये प्रवृत्तिरेव न भवति। यथा पश्यन्तु, भोजने प्रवृत्तिः भवति, समेषां भोजने प्रवृत्तिः भवति।
किमर्थं भोजने प्रवृत्ताः भवन्ति तत्रापि एतद् ज्ञानं वर्तते अत एव प्रवृत्तिर्भवति। कथं? तत्र प्रथमं ज्ञातव्यं प्रवृत्तिप्रयोजकं ज्ञानं किं, ततः ततः तद् ज्ञानजनकं ज्ञानं किं। प्रथमं किं, प्रवृत्तित्रयः अंशाः तत्र ज्ञातव्याः, तदा अनुबन्धचतुष्टयस्य ज्ञानं भवति। एतस्य लक्षणं च सङ्घटनं भविष्यति, एतस्य लक्षणस्य सङ्घटनं भविष्यति यदि अंशत्रयस्य ज्ञानं भवति चेत्। प्रथमं किं, प्रवृत्तिप्रयोजकं ज्ञानं किं, ततः प्रवृत्तिप्रयोजक तद् ज्ञानजनकं ज्ञानं किं, ततः तद्विषयत्वं। किं किं, प्रवृत्तिप्रयोजकं ज्ञानं, ततः तज्जनकं ज्ञानं, ततः तद्विषयत्वं। तद्विषयत्वं एतत् चतुर्षु वर्तते। सम्बन्धाधिकारी विषय प्रयोजन इति चतुर्ष्वपि तद्विषयत्वम् अन्तिमः यः अंशः तृतीयः अंशः वर्तते स वर्तते। तस्य सङ्घटनं करोमि। प्रवृत्तिप्रयोजकं ज्ञानं किं, प्रवृत्तिप्रयोजकं ज्ञानं किं, प्रवृत्तिजनकं ज्ञानं किं भो। प्रवृत्तिः तर्हि तत्र वक्तव्यं भो इष्टसाधनत्वप्रकारकं ज्ञानं, कृतिसाध्यत्वप्रकारकं ज्ञानं च किमस्ति, प्रवृत्तिप्रयोजकं ज्ञानं वर्तते। प्रवृत्तेः प्रयोजकं ज्ञानं किम्, इष्टसाधनत्वप्रकारकं ज्ञानं, कृतिसाध्यत्वप्रकारकं ज्ञानं किमस्ति, प्रवृत्तिप्रयोजकं ज्ञानमस्ति। यदा इष्टसाधनत्वप्रकारकं ज्ञानं भवति, कृतिसाध्यत्वप्रकारकं च ज्ञानं भवति, तदैव प्रवृत्तिः भवति, अन्यथा प्रवृत्तिरेव न भवति। अतः इष्टसाधन बलवदनिष्टान अनुबन्धिष्टत्वप्रकारकं ज्ञानमपि यद्यपि कारणत्वं स्वीक्रियते तथापि तस्य द्वेषाभावेन अन्यथा सिद्धत्वात् तदुपरि विचारः न क्रियते, अन्यत्र विचारः करणीयः। तर्हि किमस्ति, कृत्साध्यत्वप्रकारकं ज्ञानम्, इष्टसाधनत्वप्रकारकं ज्ञानं किमस्ति, यत् यावत् पर्यन्तं न भवति तावत् पर्यन्तं प्रवृत्तिरेव न भवति। कस्मिंश्चिदपि कार्ये प्रवृत्तिरेव न भवति। यथा पश्यन्तु, भोजने एव पश्यामः, यत् वयं प्रतिदिनं कुर्मः तदुपरि एव विचारं कुर्मः, तदुपरि एव विचार्यते। कथं? तत्र भोजने किमर्थं प्रवृत्तिः भवति? तत्र प्रवृत्तिः भवति भो यत् तत्र ज्ञानं वर्तते, इष्टसाधनत्वप्रकारकं ज्ञानमपि वर्तते, कृतिसाध्यत्वप्रकारकमपि ज्ञानं वर्तते। कथं? तत्र इष्टसाधनत्वप्रकारकं ज्ञानं वर्तते यत् इदं भोजनं मदिष्टसाधकम् इति ज्ञानं वर्तते। किं वर्तते? इदं भोजनं मदिष्टसाधकम्। ये भोजन क्या है? मेरे इष्ट का साधक है, मेरे क्षुधा निवृत्ति का यही साधक है। अरे भूख लगी है जो, उसकी निवृत्ति किससे होगी? इस भोजन से होगी। अतः क्षुधा निवृत्ति का साधक जो मेरा इष्ट है कि क्षुधा निवृत्ति, जो इष्ट क्या है? क्षुधा निवृत्ति। वो इष्ट का साधक क्या है? भोजन। अतः वहां पर इष्ट साधनत्व प्रकारक ज्ञान है। इष्ट साधनत्व प्रकारक ज्ञान क्या हुआ? इदं भोजनम मदिष्ट साधकम। इस ज्ञान इत्याकारक जो ज्ञान है यही क्या है? इष्ट साधनत्व प्रकारक ज्ञान है। क्यों है? क्योंकि देखिए इस ज्ञान में इदं भोजनम मदिष्ट साधकम इत्याकारक जो ज्ञान है, इस ज्ञान में भोजन विशेष है, अइष्ट साधनत्व क्या है? प्रकार है। अतः इष्ट साधनत्व प्रकारक भोजन विशेष क्या है? इष्ट साधक विशेष क्या है? ये ज्ञान है। अतः इष्ट साधनत्व प्रकार ज्ञान हो गया है। अतः इदं भोजनम इति ज्ञानम कीदृशं ज्ञानं वर्तते? इदं भोजनं मदिष्ट साधकम इत्याकारकं यद् ज्ञानं वर्तते तत् कीदृशं वर्तते? तर्हि इष्ट साधनत्व प्रकारकं ज्ञानं वर्तते। अतः एतद् ज्ञानं यदा भवति तदैव तत्र प्रवृत्तिः भवति। एतत्तु भवत्येव, अतएव सर्वेपि प्रवृत्ताः भवन्ति। आबालेभ्यः तत्र प्रवृत्तिः भवति। किमर्थं चेत् तत्र ज्ञानं वर्तते इदं भोजनं मदिष्ट साधकं। तथैव तत्र
एकम इतोपि ज्ञानम वर्तते, कृत साध्यत्व प्रकारकम ज्ञानमपि वर्तते। किम इदम भोजनम मत कृति साध्यम। इष्ट साधक मतलब मेरे इष्ट का साधक है। अकृत साध्यत्व प्रकार ज्ञान मतलब जो ज्ञान क्या हो, ये मैं इसको कर सकता हूं, ये भी ज्ञान होना चाहिए। मैं इसको कर सकता हूं और मेरे इष्ट का साधक है, तो मेरे इष्ट का साधक है ये जो ज्ञान है इष्ट साधनत्व प्रकार ज्ञान है, और मैं इसको कर सकता हूं ये जो ज्ञान है वो कृत साध्यत्व प्रकार ज्ञान। अतः कृत साध्यत्व प्रकार ज्ञान भी है वहां कि मैं भोजन कर सकता हूं, मैं भोजन कर सकता हूं। अतः ये दोनों ज्ञान है। इदम भोजनम मत कृति साध्यम, मत कृति साध्यम इदम भोजनम। अतः वहां कृत साध्यत्व प्रकार ज्ञान भी है, इष्ट साधनत्व प्रकार ज्ञान भी है। इसीलिए क्या हो जाती है, भोजने प्रवृत्ति भवति। ऐदंच ज्ञानद्वयम अवश्यमेव स्वीकरणीयम। यदा ज्ञानद्वयम भवति तदैव किं भवति, प्रवृत्ति भवति। अन्यथा पश्यन्तु चंद्रानयने प्रवृत्ति स्यात्, चंद्रा आनयने। ये तो चंद्रानयनम इष्ट साधन मदिष्ट साधकम इति ज्ञानम तो वर्तते एव। चंद्र अगर पास में आ जाए तो मेरे इष्ट का साधक कर देगा, मैं सबसे बड़ा वैज्ञानिक बन जाऊंगा, मेरी जो है पूरा इतिहास में मेरा लेख लिख जाएगा और इतिहासों के पन्ने में मेरी छवि हो जाएगी। अगर ऐसा तो इष्ट का साधक तो है ही, चंद्रानयन भी इष्ट का साधक है। और भी ग्रहों को मैं पास में कर लूं, जब चाहूं तो चढ़ जाऊं और आ जाऊं इत्यादि भी क्या है, सब इष्ट का साधक है। लेकिन फिर भी उसमें प्रवृत्ति नहीं होती है। क्यों नहीं होती है? इष्ट साधनत्व प्रकार ज्ञान तो है वहां, लेकिन क्या नहीं है, कृति साध्यत्व प्रकार ज्ञान नहीं। हम उसको कर नहीं सकते, इसीलिए हम उसमें कभी आज तक प्रवृत्ति नहीं हुए, कभी प्रवृत्ति नहीं होती। क्यों? क्योंकि हम उसको कर नहीं सकते। अतः इष्ट दोनों ज्ञान होना चाहिए, इष्ट साधन तत्व प्रकार ज्ञान और कृत साध्यत्व प्रकार ज्ञान। तो वहां कृत साध्यत्व प्रकार ज्ञान नहीं है, इसीलिए क्या नहीं होती, चंद्रायन में किसी की प्रवृत्ति नहीं होती। अतः ये दोनों ज्ञान जहां रहेंगे वहीं क्या होगी, जब होंगे तभी क्या होगी, प्रवृत्ति होगी, अन्यथा नहीं होगी। चंद्रायन में प्रवृत्ति नहीं होती क्योंकि वहां एक ज्ञान है लेकिन एक ज्ञान नहीं है। कृत साध्यत्व प्रकार ज्ञान नहीं है, इष्ट साधनत्व प्रकार ज्ञान है, लेकिन इदं चंद्रायन मत्कृत साध्यम, ये साध्यत्व प्रकार ज्ञान नहीं है। इसीलिए क्या नहीं होती, चंद्रायन में प्रवृत्ति नहीं होती। पुनः यदि कश्चित् वदति भो कृत साध्यत्व प्रकार के ज्ञानमेव स्वीक्रियताम्, किमर्थम एकमेव ज्ञानम स्वीक्रियताम्, किमर्थम कृत इष्ट साधनत्व प्रकार ज्ञानम प्रवृत्तिम प्रति कारणम स्वीक्रियते। ये दोनों ज्ञान किसके प्रति कारण है, प्रवृत्ति के प्रति कारण है। प्रवृत्तिनिष्ठ कार्यता निरूपित कारणता एतद् ज्ञान द्वय वर्तते। इष्ट साधनत्व प्रकार ज्ञान कृत साध्यत्व प्रकार ज्ञान निष्ठ कारणता निरूपिता च कार्यता प्रवृत्तौ वर्तते। अतः प्रवृत्तिनिष्ठ कारणता किमर्थम ज्ञानद्वय स्वीक्रियते, एकस्मिन्नेव ज्ञाने किमर्थम न स्वीक्रियते। कृत साध्यत्व प्रकार ज्ञानेव स्वीक्रियता तर्हि वदति भो यदि कृत साध्यत्व प्रकार ज्ञाने स्वीक्रियते एकमेव प्रवृत्तिं प्रति कारणं स्वीक्रियते तदा किं भवति, जलताडनं भवति। कस्मिंश्चिदपि पात्रे किमस्ति, जलमस्ति, तत्र किं भवति, जलताडनं करोति। जल किसी पात्र में भरा हुआ है, किसी गिलास में, किसी पात्र में, किसी लोटे में, टंकी में, कोई जा करके क्या करे, उसको डंडे से हिलाने लगे, इधर उधर हाथ से हिलाने लगे, ऐसे ऐसे हिलाता रहे पूरा दिन। क्यों हिलाने, वो जल को हिलाने में क्यों प्रवृत्ति नहीं होती? कर तो सकता है ना उसको, कोई भी जाके बैठ के कर सकता है, इसको ऐसे करता रहे 4-6-10 घंटा। जैसे लव सिद्धांत लेके रटने लगते हैं लड़के
5-5 घंटा, 6-6 घंटा, 8-8 घंटा, 10-10 घंटा रटते रहते हैं। उसी तरह से क्या करे, कोई बैठ जाए टंकी के ऊपर और 10-10 घंटे उस जल को हिलाता रहे, क्योंकि कर तो सकता है ना। अतः जल ताडने प्रवृत्ति ही भवति न भवति। किमर्थम? तत्र यद्यपि जलताडनम मत्कृति साध्यम, ये तो ज्ञान है। जल ताडन क्या है? मत्कृति साध्यम, वहां साध्यकृत साध्यत्व प्रकारक ज्ञानं तो वर्तते, किंतु इष्ट साधनत्व प्रकारकं ज्ञानं नास्ति। अतएव तत्र प्रवृत्ति जलताडने प्रवृत्ति न भवति। यतो हि तत्र जलताडनं मदिष्ट साधकम इत्याकारकं ज्ञानं नास्ति। अतः इष्ट साधनत्व प्रकारकं ज्ञानं नास्ति। अतएव जलताडने कस्यापि प्रवृत्ति न भवति। आनंद लेने के लिए कुछ क्षण न कहें कि हिला डुला देता है कोई, लेकिन उसको कहो कि 4 घंटे 6 घंटे लगे हिलाने, तो ऐसा संभव नहीं, क्योंकि वहां यही ज्ञान नहीं है। क्या? इष्ट साधनत्व प्रकारकं ज्ञानं नास्ति। अतः ये दोनों ज्ञान क्या है? प्रवृत्ति के प्रति कारण है। इष्ट साधनत्व प्रकार ज्ञान और कृत साध्यत्व प्रकारकं इति उभयमपि ज्ञानं किमस्ति? प्रवृत्तिं प्रति कारणं वर्तते। अतः प्रवृत्तिनिष्ठ कार्यता निरूपिता इष्ट साधनत्व प्रकार ज्ञान, कृत साध्यत्व प्रकार ज्ञान निष्ठा कारणता वर्तते। अतः ये दोनों ज्ञान अवश्यमेव स्वीकर्तव्यम। तथैव प्रकृतस्थलेपि पश्यन्तु। वैयाकरण सिद्धांत कौम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। अत्रापि किं करणीयं? ग्रंथादौ एव अनुबंध चतुष्टयस्य निरूपणं करणीयम्। यदि वक्तुः एतद् ज्ञानम् उभयमपि ज्ञानं भवति तदैव किं भवति? तस्य अध्ययने प्रवृत्तिः भवति, अन्यथा तस्य अध्ययने एव प्रवृत्तिः न भवति। बहवः छात्राः न पठन्ति, तेषाम् अनुबन्धज्ञानमेव न भवति, अत एव ते न पठन्ति। यदि अनुबन्धज्ञानं भवति चेत् अवश्यमेव तेपि पठिष्यन्ति, अत्र संशयः सन्देहः नास्ति। इतः ततः केवलं भ्रमन्ति, न पठन्ति। तत्र कारणं किम्? अनुबन्धज्ञानस्य अभावः। अतः अनुबन्धज्ञानम् अवश्यमेव करणीयम् इति धिया अत्रापि अनुबन्धं कथम्? तर्हि अत्रापि ज्ञानं वर्तते। यदि एतद्द्वयमपि उभयमपि यदा ज्ञानं भवति तदैव वैयाकरण सिद्धांत कौमुदी अध्ययने कस्यापि छात्रस्य प्रवृत्तिः भवति, अन्यथा प्रवृत्तिरेव न भवति तस्य। यदा तस्य ज्ञानं भवति, अहं वैयाकरण सिद्धांत कौमुदी मदिष्ट साधकं, वैयाकरण सिद्धांत कौमुदी अध्ययनं मदिष्ट साधकं, अपि च वैयाकरण सिद्धांत कौमुदी अध्ययनं मत्कृति साध्यम् इति उभयमपि यदा ज्ञानं भवति तदैव किं भवति? तस्य ग्रंथाध्ययने वैयाकरण सिद्धांत कौमुदी अध्ययन रूप कार्ये तस्य प्रवृत्तिः भवति, अन्यथा तस्य वैयाकरण सिद्धांत कौमुदी अध्ययन रूपे कार्ये प्रवृत्तिरेव न भविष्यति। तस्मात् तत्र ज्ञातव्यं वैयाकरण सिद्धांत कौमुदी मदिष्ट साधकं, वैयाकरण सिद्धांत कौमुदी च अध्ययनं च मत्कृति साध्यम्। अतः वैयाकरण सिद्ध अत्रापि किमस्ति? ज्ञानं वर्तते। ज्ञानं भवेत् तदैव किं भवति? प्रवृत्तिः भवति, अन्यथा तस्य प्रवृत्तिः न भवितुम् अर्हति। तर्हि ज्ञानं वर्तते। वैयाकरण सिद्धांत कौमुदी मदिष्ट साधकं, वैयाकरण सिद्धांत कौमुदी अध्ययनं मदिष्ट साधकं, अवैयाकरण सिद्धांत कौमुदी अध्ययनं मत्कृति साध्यम् इति यदा ज्ञानं भवति तदैव किं भवति? तस्य प्रवृत्तिः भवति। एतद् ज्ञानम् अर्थात् इष्ट साधनत्व प्रकारक ज्ञानं, कृत साध्यत्व प्रकारक ज्ञानं, एतद् ज्ञानं च कथं भवति? केन ज्ञानेन भवति? तर्हि विषय संबंध अधिकारी प्रयोजन एतद् ज्ञानेन किं भवति? इष्ट साधनत्व प्रकार ज्ञानस्य ज्ञानं भवति, कृत साध्यत्व प्रकार ज्ञानस्य ज्ञानं भवति। एतद् उभय ज्ञानस्य ज्ञानं तदैव भवति यदा संबंध ज्ञानेन, अधिकारी ज्ञानेन, विषय ज्ञानेन, प्रयोजन ज्ञानेनैव किं भवति?
इष्ट साधनत्व प्रकार ज्ञानं भवति, कृत साध्यत्व प्रकारकं ज्ञानं च भवति। केन? विषय संबंध अधिकारी प्रयोजन इति ज्ञानेन। तस्मात् इष्ट साधनत्व प्रकारकं यद् ज्ञानं, कृत साध्यत्व प्रकारकं चेत् ज्ञानं, तादृश ज्ञान जनकं ज्ञानं किं? विषय ज्ञानं, संबंध ज्ञानं, अधिकारी ज्ञानं, प्रयोजन ज्ञानं। ज्ञातं न वा? प्रवृत्ति प्रयोजकं ज्ञानं किम् इत्युक्ते प्रवृत्ति जनकं ज्ञानं किम्? इष्ट साधन कृत साध्यत्व प्रकारकं ज्ञानं, इष्ट साधनत्व प्रकारकं ज्ञानं। इष्ट साधनत्व प्रकारकं ज्ञानं, कृत साध्यत्व प्रकारकं ज्ञानं, एतदुभय ज्ञान जनकं ज्ञानं किम्? विषय ज्ञानं, संबंध ज्ञानं, अधिकारी ज्ञानं, प्रयोजन ज्ञानम् इति प्रवृत्ति प्रयोजकं यद् ज्ञानं, तादृश ज्ञान जनकं यद् ज्ञानं किं जातं? संबंध ज्ञानम्, अधिकारी ज्ञानं, विषय ज्ञानं, प्रयोजन ज्ञानं। तादृश ज्ञान विषयत्वं कुत्र वर्तते? संबंधाधिकारी विषय प्रयोजन इति चतुर्ष्वपि। अतः एते चत्वारः अनुबन्धाः अनुबन्धपदवाच्याः भवन्ति। तस्मादत्र सिद्धं जातं यत् किमस्ति? संबंधाधिकारी विषय प्रयोजन इति अवश्यमेव ग्रन्थादौ वक्तव्यम्। एतेषाम् उल्लेखः अवश्यमेव करणीयम्। तर्हि सम्बन्धः अत एव तत्र लिखितं किं? वैयाकरणसिद्धान्ताः विषयः तज्ज्ञानं प्रयोजनं तज्जिज्ञासु अधिकारी। वैयाकरणसिद्धान्ताः विषयः तज्ज्ञानं प्रयोजनं तज्जिज्ञासु अधिकारी। वैयाकरणसिद्धान्ताः ये विषयाः भवन्ति, तज्जिज्ञासवः वैयाकरण सिद्धांत तत्व जिज्ञासवः ये भवन्ति। वैयाकरण सिद्धांत को जानने वाले ही इसके क्या हैं? अधिकारी हैं। और वैयाकरण सिद्धांत और प्रयोजन और ग्रंथ का प्रतिपाद्य प्रतिपादक भाव, साध्य साधन भाव संबंध है। और वैयाकरण तत्व ज्ञान, वैयाकरण का ज्ञान ही क्या है? प्रयोजन। अब वैयाकरण सिद्धांत तत्व ज्ञान का जो जिज्ञासु है वही क्या है? इसका अधिकारी है। इतना कह देने से चांडाल आदि में भी अतिव्याप्ति हो जाएगी। वो भी क्या हो जाएंगे? इसके अधिकारी होने लगेंगे, दुष्ट प्रकृति के जो हैं। इसलिए कह दीजिए वहां भी कि जो अधीत काव्यादि कोशादि हैं और जो संस्कारित है द्विजादि हैं वही क्या है? इसके अधिकारी। तस्मादिन सिद्धं जातं यत् किमस्ति? वैयाकरण सिद्धांताः विषयः तज्ज्ञानं प्रयोजनं तज्जिज्ञासु अधिकारी। वो विषय का ज्ञान, विषय के ज्ञान से किसका ज्ञान होता है? इष्ट साधनत्व प्रकारक, कृत साध्यत्व प्रकारक, दोनों का ज्ञान होता है विषय के ज्ञान से। आप विषय जब जानेंगे कि ये विषय क्या है, उपनिषद है, रामायण है, गीता है, महाभारत है, वैयाकरण सिद्धांत है, क्या है, जब विषय को जानेंगे तभी ये ज्ञान होगा कि मैं इसको कर सकता हूं और मेरे इष्ट का साधक है। बिना विषय को जाने आप ये कैसे जान सकते हैं कि ये मेरे इष्ट का साधक है और मैं इसको कर सकता हूं? मत्कृत साध्य है। अतः ये दोनों ज्ञान कैसे होंगे? जब विषय का ज्ञान होगा। तो विषय के ज्ञान से ये दोनों ज्ञान हो जाते हैं। और अधिकारी का ज्ञान, अधिकारी के ज्ञान से कृत साध्यत्व प्रकार ज्ञान होता है और प्रयोजन के ज्ञान से इष्ट साधनत्व प्रकार ज्ञान होता है और संबंध का दोनों में होता है। इष्ट साधनत्व प्रकार ज्ञान, कृत साध्यत्व प्रकार ज्ञान संबंध से। अतः एवं रीत्या अनुबंध चतुष्टयस्य निरूपणं संजातं वर्तते संक्षेपेण। तस्य संघटनमपि संजातं प्रवृत्ति प्रयोजकं यज्ञानं किम् इष्ट साधनत्व प्रकार ज्ञानं कृसाध्यत्व प्रकार ज्ञानं तज्जनकं यज्ञानं किम् विषय संबंधाधिकारी विषय प्रयोजन इति तद्ज्ञानं तद्ज्ञान विषयत्वं संबंधाधिकारी विषय प्रयोजन इति चतुर्ष्वपि। अतः एते किं भवन्ति? अनुबन्धाः भवन्ति, अनुबन्धपदवाच्याः भवन्ति। अतः वैयाकरण सिद्धान्ताः विषयः तज्ज्ञानं प्रयोजनं तज्जिज्ञासुरधिकारी। यद्यपि अत्रापि बहु प्रपंचितं वर्तते शास्त्रेषु, किन्तु
न वदामि इत्येव उक्त्वा विरमामि। अग्रे संज्ञाप्रकरणतः पाठः भविष्यति। पुनः यथा समयं सूचनां दास्यामि। मङ्गलाचरणोपरि विचारः प्रायः सञ्जातः वर्तते। पुनः अग्रिमपाठे मिलामः। सूचनां भवन्तं कृते अवश्यमेव दास्यामि ग्रुप् मध्ये, पश्यन्तु। संज्ञाप्रकरणतः अधुना अग्रे पाठः भविष्यति। अद्य एतावदेव उक्त्वा विरमामि। पुनः फिर से गणतंत्र दिवस की सभी को हार्दिक शुभकामनाएं, बधाइयाँ। और आप सभी ने बड़े आनंद से अवश्य ही गणतंत्र दिवस को मनाया होगा। और हमारे जो वीर सपूत हैं, जो राष्ट्रभक्त थे, सभी ने उनको स्मरण किया होगा। वो स्मरण करने का दिन था। अतः सभी को 26 जनवरी की, गणतंत्र दिवस की हार्दिक शुभकामनाएं, बधाइयाँ। और सभी लोग कुशल रहिए, अच्छे से रहिए, भगवान विश्वनाथ से कामना है। इतना ही कह करके हम अपनी वाणी को विराम देते हैं। हरिओम। सभी को नमो नमः। महादेव।